सीता वसवस्वा त्वा वसवो वसवस्वा प्रप्रत्वा वसवो वसवस्वा प्रा प्रत्वा त्वा प्रबृहन्तु बृहन्तु प्रत्वा त्वा प्रबृहन्तु प्रबृहन्तु बृहन्तु प्रप्रबृहन्तु गायत्रेण गायत्रेण बृहन्तु प्रप्रबृहन्तु गायत्रेण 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 बृहन्तु बृहन्तु गायत्रेण छन्दसा छन्दसा गायत्रेण बृहन्तु बृहन्तु गायत्रेण छन्दसा गायत्रेण छन्दसा छन्दसा गायत्रेण गायत्रेण छन्दसा अग्नेरग्नेश्छन्दसा गायत्रेण गायत्रेण छन्दसा अग्नेः छन्दसा छन्दसा अग्नेः प्रियं प्रियमग्नेश्छन्दसा छन्दसा अग्नेः प्रियम् अग्नेः प्रियं प्रियमग्नेरग्नेः प्रियं पाथः पाथः प्रियमग्नेरग्नेः प्रियं पाथः पाथः प्रियं प्रियं पाथः उपपाथः प्रियं प्रियं पाथः पाथः उपपाथः पाथः उपेः ह्युपपाथः पाथः उपेः ह्युपोपेः रुद्रा रुद्रा इह्युपोपेः रुद्राः रुद्रा रुद्रा इह रुद्रास्त्वा त्वा रुद्रा इह रुद्रास्त्वा त्वा रुद्रा रुद्रास्त्वा प्रप्रत्वा रुद्रा रुद्रास्त्वा प्रप्रत्वा त्वा प्रबृहन्तु बृहन्तु प्रत्वा त्वा प्रबृहन्तु बृहन्तु प्रप्रबृहन्तु त्रैष्टुभेन त्रैष्टुभेन बृहन्तु प्रप्रबृहन्तु त्रैष्टुभेन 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 बृहन्तु बृहन्तु त्रैष्टुभेन छन्दसा छन्दसा त्रैष्टुभेन बृहन्तु बृहन्तु त्रैष्टुभेन छन्दसा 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 त्रैष्टुभेन त्रैष्टुभेन छन्दसेन्द्रस्येन्द्रस्य छन्दसा त्रैष्टुभेन त्रैष्टुभेन छन्दसेन्द्रस्य छन्दसेन्द्रस्येन्द्रस्य छन्दसा छन्दसेन्द्रस्य प्रियं प्रियमिन्द्रस्य छन्दसा छन्दसेन्द्रस्य प्रियं प्रियं प्रियमिन्द्रस्येन्द्रस्य प्रियं पाथः पाथः प्रियमिन्द्रस्येन्द्रस्य प्रियं पाथः प्रियं पाथः पाथः प्रियं प्रियं पाथ उपोपपाथः प्रियं प्रियं पाथ उपोपपाथः पाथः उपेः ह्युपपाथः पाथः उपेः उपेः ह्युपोपेह्यादित्या आदित्या इह्युपोपेह्यादित्याः आदित्या इहेत्यादित्यास्त्वा त्वादित्या इहेत्यादित्यास्त्वा आदित्यास्त्वा त्वादित्या आदित्यास्त्वा प्रप्रत्वादित्या आदित्यास्त्वा प्रप्रत्वा त्वा प्रबृहन्तु बृहन्तु प्रत्वा त्वा प्रबृहन्तु प्रबृहन्तु बृहन्तु प्रप्रबृहन्तु जागतेन जागतेन बृहन्तु प्रप्रबृहन्तु जागतेन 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 बृहन्तु बृहन्तु जागतेन छन्दसा छन्दसा जागतेन बृहन्तु बृहन्तु जागतेन छन्दसा जागतेन छन्दसा छन्दसा जागतेन जागतेन छन्दसा विश्वेषां विश्वेषां छन्दसा जागतेन जागतेन छन्दसा विश्वेषां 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 छन्दसा छन्दसा विश्वेषां देवानां देवानां विश्वेषां छन्दसा छन्दसा विश्वेषां देवानां विश्वेषां देवानां देवानां विश्वेषां विश्वेषां देवानां प्रियं प्रियं देवानां विश्वेषां विश्वेषां देवानां प्रियं देवानां प्रियं प्रियं देवानां देवानां प्रियं पाथः पाथः प्रियं देवानां देवानां प्रियं पाथः पाथः प्रियं प्रियं पाथ उपोपपाथः प्रियं प्रियं पाथ उपोपपाथः पाथः उपेः ह्युपपाथः पाथः उपेः उपेः ह्युपोपेः मान्दासु मान्दासु ह्युपोपेः मान्दासु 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 ते ते मान्दासु मान्दासु ते मान्दासु ते ते मान्दासु मान्दासु ते शुक्र शुक्र ते मान्दासु मान्दासु ते शुक्र शुक्र ते ते शुक्र शुक्रगो शुक्रगो शुक्र ते ते शुक्र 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 शुक्रगो शुक्रगो शुक्र शुक्र शुक्रमा शुक्रगो शुक्र शुक्र शुक्रमा शुक्रगो शुक्रमा धो नोमि धो नोम्या शुक्रगो शुक्रमा धो नोमि आधो नोमि धो नोम्याधो नोमि भन्दनासु भन्दनासु धो नोम्याधो नोमि भन्दनासु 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 धो नोमि भन्दनासु कोतनासु कोतनासु भन्दनासु धो नोमि भन्दनासु कोतनासु भन्दनासु कोतनासु कोतनासु भन्दनासु भन्दनासु कोतनासु नूतनासु नूतनासु कोतनासु भन्दनासु भन्दनासु कोतनासु नूतनासु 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 कोतनासु कोतनासु नूतनासु रेषेषु रेषेषु नूतनासु कोतनासु कोतनासु नूतनासु रेषेषु नूतनासु रेषेषु रेषेषु नूतनासु नूतनासु रेषेषु मेषेषु मेषेषु रेषेषु नूतनासु नूतनासु रेषेषु मेषेषु रेषेषु
సురేషేషు రేషి రేషేషు వాసేషు మేషేషు వాసేషు వాసేషు మేషేషు మేషేషు వాసేషు విశ్వభృత్సు విశ్వభృత్సు వాసేషు మేషేషు మేషి వాసేషు విశ్వభృత్సు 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 వాసేషు విశ్వభృత్సు మాధ్యేషు మాధ్యేషు విశ్వభృత్సు వాసేషు వాసి విశ్వభృత్సు మాధ్యేషు విశ్వభృత్సు మాధ్యేషు మాధ్యేషు విశ్వభృత్సు విశ్వభృత్సు మాధ్యేషు కకుహాసు కకుహాసు మాధ్యేషు విశ్వభృత్సు విశ్వభృత్సు మాధ్యేషు కకుహాసు విశ్వభృత్స్వితి విశ్వభృత మాధ్యేషు కకుహాసు కకుహాసు మాధ్యేషు మాధ్యేషు కకుహాసు శుక్రాసు శుక్రహాసు మాధ్యేషు మాధ్యేషు కకుహాసు శక్వరేషు గుహాసు శక్వరేషు శుక్రాసు శుక్రాసు శక్వరేషు గుహాసు గుహాసు శక్వరేషు శుక్రాసు శక్వరేషు శుక్రాసు శుక్రాసు శక్వరేషు శక్వరేషు శుక్రాసు తే తే శుక్రాసు శక్వరేషు శక్వర్ శుక్రాసు